नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। समस्सुटि समः सुटि इति पदच्छेदः द्विपदं सूत्रम्। समः इति सम् इति शब्दस्य षष्ठी विभक्ति एकवचनं, सुटि इति सुट् इति शब्दस्य सप्तमी विभक्ति एकवचनं। समः इति षष्ठी विभक्ति एकवचनं, सुटि इति सुट् इति शब्दस्य सप्तमी विभक्ति एकवचनं। मतुवसो ऋसुम्बुद्धौ छन्दसि इति सूत्रात् रुः इति प्रथमान्तम् अनुवर्तते। रु इत्यत्र उकारः अनुनासिकः, अतः उपदेशे अजनुनासिक इति सूत्रेण इत्संज्ञायां तस्य लोपः इति लोपः भवति। एवञ्च समस्सुटि इति सूत्रस्य अर्थः इत्थं फलति। समो रुः स्यात् सुटि इति। समः सम् इति उपसर्गस्य, रुः इति आदेशः भवति सुट् प्रत्यये परे। अत्र अलोन्त्यस्य इत्यनेन अयं ऋ मकारस्य स्थाने भवति। तदनन्तरं सूत्रम् अत्रानुनासिकः पूर्वस्य तु वा इति। अत्र अनुनासिकविधायकम् इदं सूत्रं। समस्सुटि इति सूत्रं तु समः मकारस्य ऋ इति आदेशविधायकं सूत्रम्। उदाहरणे स्पष्टं भविष्यति। अत्रानुनासिकः पूर्वस्य तु वा इति अनुनासिकविधायकं सूत्रं। पदच्छेदः अत्र अनुनासिकः पूर्वस्य तु वा इति पदच्छेदः पञ्चपदात्मकं सूत्रम्। अत्र इति अव्ययम्, अनुनासिकः इति प्रथमा विभक्ति एकवचनं, पूर्वस्य इति पूर्व इति शब्दस्य षष्ठी विभक्ति एकवचनं, तु इति अव्ययं, वा इति विकल्पार्थकम् अव्ययम्। नासिकाम् अनुगतः इति अनुनासिकः। गत्यादेः क्रान्ताद्यर्थे द्वितीयया इत्यनेन समासः। अत्र सूत्रे अत्र इत्यनेन रु प्रकरणं गृह्यते। अत्र एकादश वा द्वादश सूत्राणि सन्ति अस्मिन् प्रकरणे। अत्र इत्युक्ते रु प्रकरणं गृह्यते। अष्टमाध्याये तृतीयपादे आदौ इमानि सूत्राणि वर्तन्ते। मतुवसो ऋसुम्बुद्धौ छन्दसि इति सूत्रात् रु इति अनुवर्तते, षष्ठ्या विपरिणम्यते। एवञ्च अत्रानुनासिकः पूर्वस्य तु वा इति सूत्रस्य अर्थः इत्थं फलति। अत्र रुप्रकरणे रोः पूर्वस्य अनुनासिकः वा स्यात्। रोः पूर्वस्य उकारानुबन्धविशिष्टरेपस्य पूर्वं यः अच् वर्तते तस्य अनुनासिक आदेशः अनेन सूत्रेण विकल्पेन विधीयते। अनुनासिक आदेशः न भवति इति पक्षे अनुस्वार आदेशः भवति। तथा हि अनुस्वारविधायकं सूत्रम् अनुनासिकात् परोनुस्वारः। अनुनासिकात् परः अनुस्वारः इति पदच्छेदः त्रिपदं सूत्रम्। यद्यपि अत्र पञ्चपदात्मकं सूत्रम् इति लिखितमस्ति, भ्रमात् एवं लेखनं सञ्जातं। त्रिपदात्मकमिदं सूत्रम् अनुनासिकात् परः अनुस्वारः इति। अनुनासिकात् इति अनुनासिक इति शब्दस्य पञ्चमी विभक्ति एकवचनं, परः इति प्रथमा विभक्ति एकवचनं, अनुस्वारः इति प्रथमा विभक्ति एकवचनं विधीयमानम्। अनेन सूत्रेण अनुस्वारः विधीयते। नासिकाम् अनुगतः इति अनुनासिकः। अनुनासिकात् इति पञ्चमी, सा च पञ्चमी ल्यब् लोपे पञ्चमी। ल्यब् लोपे कर्मण्यधिकरणे च ल्यब् लोपे सति तत्र या पञ्चमी वर्तते तस्याः ल्यब् लोपे पञ्चमी इति नाम। अतः ल्यब् लोपपञ्चम्याम् अनुनासिकं विहाय इति अर्थः आगच्छति। अनुनासिकं विहाय। मतुवसो ऋसुम्बुद्धौ छन्दसि इति सूत्रात् रु इति अनुवर्तते, षष्ठ्या विपरिणम्यते। सूत्रार्थः अनुनासिकं विहाय रोः पूर्वस्मात् परः अनुस्वारागमः स्यात् इति। अनुनासिकं विहाय, अनुनासिकः विकल्पेन भवति इति पूर्वसूत्रेण उक्तम्। अनुनासिकः न भवति इति पक्षे उकारानुबन्धविशिष्टरेपात् पूर्वं पूर्वस्मात् परः परः अनुस्वारागमः भवति। अग्रे
खरवसानयोर्विसर्जनीयः खरवसानयोः विसर्जनीयः इति पदच्छेदः द्विपदम् इदं सूत्रं खरवसानयोः इति खरवसान इति शब्दस्य सप्तमी विभक्ति एकवचनं विसर्जनीयः इति प्रथमा विभक्ति एकवचनं विधीयमानम् अनेन सूत्रेण विसर्जनीयः विधीयते खर् नाम प्रत्याहारः अवसानं खर् च अथवा खर् च अवसानं च खरवसाने तयोः खरवसानयोः चार्थे द्वन्द्वः इति सूत्रेण इतरेतरयोगद्वन्द्वः अत्र समासः पदस्य इति अधिक्रियते रोरि इति सूत्रात् रः इति षष्ठ्यन्तं पदम् अनुवर्तते रः इति षष्ठ्यन्तं पदम् अनुवर्तते पदस्य इति रः इत्यस्य विशेषणं पदस्य इति षष्ठ्यन्तं रः इति षष्ठ्यन्तं पदस्य इति रः इति षष्ठ्यन्तस्य विशेषणं विशेषणत्वात् येन विधिस्तदन्तस्य इत्यनेन तदन्तविधिः खरि अवसाने च परे अवसानं नाम विरामोवसानं वर्णानाम् अतिशयेन अभावः अवसानसंज्ञा स्यात् एकस्य वर्णस्य उच्चारणानन्तरं ततः अग्रे वर्णाः न भवन्ति चेत् अन्त्ये विद्यमानस्य वर्णस्य अवसानम् इति संज्ञा तेन सूत्रेण अधीता अस्माभिः संज्ञाप्रकरणे तत् पाठितञ्च खरि अवसाने च परे पदान्तस्य रेपस्य विसर्गः स्यात् अत्र पश्यतु उदाहरणं संस्कर्ता संस्कर्ता इति समस्सुटि इत्यस्य उदाहरणम् इदमेव अत्रानुनासिकः पूर्वस्य वा इत्यस्यापि उदाहरणम् इदमेव अनुनासिकात् परोनुस्वारः इति सूत्रस्यापि उदाहरणम् इदमेव तथा हि संपुङ्कानां सो वक्तव्यः इति एकं वार्तिकमस्ति सम् इति उपसर्गः पुम् इति पुंसशब्दः कान् इति किं शब्दस्य पुल्लिङ्गे प्रथमा विभक्ति द्वितीया विभक्ति बहुवचनम् एतेषां यः ऋ पुम् इत्यत्र समस्सुटि इत्यत्र इदानीं मकारस्य रु भवति तदनन्तरं ऋ इत्यस्य विसर्गः भवति तस्य विसर्गस्य सकारादेशः अनेन वार्तिकेन भवति संपुङ्कानां सो वक्तव्यः इति वार्तिकम् पश्यतु इदानीं कृ धातोः त्रच् प्रत्यये कर्ता इति रूपं संपरिभ्यां करोतौ भूषणे इति एकं सूत्रमस्ति यद्यपि अस्मिन् वर्षे पाठ्यक्रमे नास्ति बहिः वर्तते सम् इति उपसर्गयोगे परि इति उपसर्गयोगे कृ धातुः यदा भूषणे अर्थे गम्यते तदानीं कृ धातोः सुट् इति आगमः भवति अवगतं वा सम् इति उपसर्गयोगे कृ धातुः यदि भूषणार्थे वर्तते तदानीं धातोः सुट् इति आगमः भवति हलन्त्यम् उपदेशे इति संज्ञा सु इति अवशिष्यते एवञ्च सु अयं टित् टित्वात् कृ इत्यस्य विहितः अतः तस्य आद्यवयवत्वेन भवति सम् सु कर्ता इति जातम् इदानीं समस्सुटि अत्र सम् अस्ति अतः मकारस्य सुटि परे सुट् अस्ति सुटि समस्सुटि इति सुटि सप्तमी तस्मिन् इति निर्दिष्टे पूर्वस्य सुडव्यवहितपूर्वत्वस्य सम् इत्यस्य मकारस्य ऋ इति आदेशः अनुबन्धलोपे ऋ इति भवति सर् स्कर्ता इति जातम् इदानीम् अत्रानुनासिकः पूर्वस्यत्वा ऋ प्रकरणे अस्ति समस्सुटि इति अत्रानुनासिकः पूर्वस्यत्वा अत्र ऋ प्रकरणे रोः पूर्वस्य अनुनासिकः विकल्पेन भवति अनुनासिकः भवति इति पक्षे सर् स्कर्ता इति रूपम् अनुनासिकः न भवति इति पक्षे अत्र पश्यतु एवं स्थिते सर् अयम् अनुस्वारः न सकारोत्तरवर्ति अकारस्य अवयवः नापि रेफस्य अवयवः अयम् अनुस्वारः स्वतन्त्रः अत एव सूत्रार्थे अत्र पश्यतु अनुनासिकं विहाय रोः पूर्वस्मात् परः अकारात् परः अयं स्वतन्त्रः अनुस्वारः आगमः भवति सर् स्कर्ता इति जातम् इदानीं खरवसानयोर्विसर्जनीयः खरि अवसाने च परे अत्र कर् अस्ति स्कर्ता इत्यत्र सकारः खर् अस्ति अतः खरि अवसाने च परे रेपस्य विसर्गः इति विसर्गः अत्रापि खरवसानयो इत्यनेन विसर्गः विसर्गे
इदानीं सम्पुङ्कानां सोवक्तव्यः अयं सम् इति शब्दः इति कृत्वा उभयत्रापि विसर्गस्य स्थाने सकारः आदेशः भवति। सम्पुङ्कानां सोवक्तव्यः संस्कर्ता संस्कर्ता मेलने संस्कर्ता संस्कर्ता इति रूपं। सिद्धान्तकौमुद्यान्तु संस्कर्ता इत्यस्य 800 रूपाणि प्रदर्शितानि सन्ति। 108 रूपाणि सन्ति। अग्रे पुमः खयं परे इति सूत्रम्। पुमः खयि अम्परे इति पदच्छेदः त्रिपदम् इदं सूत्रम्। पुमः इति पुंस् इति शब्दस्य षष्ठी विभक्ति एकवचनं। पुम् इति अनुकरणस्य पुंस् इति शब्दस्य पुम् इति अनुकरणस्य षष्ठी विभक्ति एकवचनं पुमः इति। यद्यपि पुंस् इति शब्दस्य पुंसः इति भवति, किन्तु पुम् सकारालोपानन्तरं पुम् इति शब्दस्य अनुकरणं षष्ठी विभक्ति एकवचने पुमः इति। खै नाम प्रत्याहारः, खयि इति सप्तमी विभक्ति एकवचनम्। अम्परे इति सप्तमी विभक्ति एकवचनम्। अं परः यस्मात्, अं नाम प्रत्याहारः। अं प्रत्याहारे अयूरु उल्रु एयो अयौ हयवरल ञामागणन इति एते वर्णाः सन्ति। अं परः यस्मात् इति अं परः बहुव्रीहिसमासः, तस्मिन् अम्परे। अन्यपदार्थः अत्र खै। उदाहरणे स्पष्टं भविष्यति। मतुवसोरुसुं बुद्धौ छन्दसे इति सूत्रात् रुः इति प्रथमान्तम् अनुवर्तते। रु इत्यत्र उकारः इत्संज्ञकः। एवञ्च सूत्रार्थः अम्परे खै पुमः रुः स्यात्। अम्परे खै पुम् इति शब्दस्य रु इति आदेशः भवति। उपदेशे अजन्नास्केत् इति उकारस्य संज्ञा रु इति, स च अलोन्त्यस्य इत्यनेन अन्त्यस्य भवति। पुम् इति मकारस्य भवति। पुमान् कोकिल इव इति लौकिकविग्रहवाक्यं। तत्र पुंस् शब्दः पुंस् कोकिलः इति स्थिते। इदानीं संयोगान्तस्य लोपः इत्यनेन सकारस्य लोपः। पुं कोकिलः इति अस्ति। पुं कोकिलः। पुं कोकिलः इति स्थिते पुमः खयं परे। अं परे खयि। अत्र अम् अस्ति, ओकारः, कु अस्ति, खै। खै ख फ छ ठ थ चटतौ कपै वर्गस्य प्रथमद्वितीयवर्णः। ककारः खै अस्ति, तस्मात् परे अम् अस्ति, ओकारः। अतः पुम् इति शब्दस्य रु आदेशः स च अलोन्त्यस्य इति मकारस्य स्थाने भवति। पुर् कोकिलः। अत्रापि तथैव अनुस्वारपक्षे, अनुनासिकपक्षे, अनुस्वारपक्षे, अनुस्वारपक्षेपि तथैव पुर् कोकिलः इति अस्ति। इदानीम् अत्रानुनासिकः पूर्वस्यत् वा इति सूत्रेण अत्र रोः पूर्वम् अनुनासिकः भवति। अनुनासिकात् पुरोनुस्वारः इति सूत्रेण रेफात् पूर्वस्य उकारस्य उकारात् परे अनुस्वारागमः भवति। तथा भवति चेत् पुर् कोकिलः इति जातम्। इदानीं खरवसानयोर्विसर्जनीयः। खर् अस्ति, ओकारः उभयत्रापि, अतः खरवसानयोर्विसर्जनीयः इत्यनेन रेपस्य विसर्गः पुः कोकिलः पुः कोकिलः इति। इदानीं सम्पुङ्का कुः वः कः वः च इति प्राप्नोति। तद्बाधित्वा सम्पुङ्कानां सो वक्तव्यः इत्यनेन अत्र सकारः भवति। पुस् कोकिलः पुप्स् कोकिलः। मेलने पुंस् कोकिलः पुंस् कोकिलः इति रूपद्वयं सिद्ध्यति। इमानि सर्वाण्यपि सूत्राणि अतीव मुख्यानि भवन्ति। परीक्षायाम् 8 अङ्कानां कृते, 6 अङ्कानां कृते, 2 अङ्कयोः कृते अथवा 20 अङ्कानां कृते प्रष्टुम् अवसरः वर्तते। अग्रे सूत्रं नश्छव्यप्रशाम् इति। नः छवि अप्रशान् इति पदच्छेदः त्रिपदं सूत्रम्। नः इति न इति शब्दस्य षष्ठी विभक्ति एकवचनं। छौ नाम प्रत्याहारः। छ ठ थ चटत इति एते वर्णाः ख छ ठ थ चटत इति एते वर्णाः अत्र सन्ति प्रत्याहारे। छवि इति सप्तमी विभक्ति एकवचनम्। अप्रशान् इति लुप्तषष्ठ्यन्तं पदम्। यद्यपि अप्रशानः इति वक्तव्यमासीत्, किन्तु अप्रशान् इति लुप्तषष्ठ्यन्तं पदम्। पुमः खयं परे इति सूत्रात् अम्परे इति अनुवर्तते। पदस्य इत्यधिक्रियते। नः इति पदस्य इत्यस्य विशेषणम्। अतः तदन्तविधिः येन विधिस्तदन्तस्य इति सूत्रेण। अं परः यस्मात् इति अम्परः बहुव्रीहिसमासः। अन्यपदार्थः छौ।
अत्र खै इति अस्ति, अन्यथा लिखितं छौ इति वक्तव्यं। मतुवसौरुसम्बुद्धौ छन्दसि इति सूत्रात् रुः इति प्रथमान्तम् अनुवर्तते। रु इत्यत्र उकारस्य इत्संज्ञा भवति। एवञ्च नश्चव्यप्रशान् इति सूत्रस्य अर्थः अम्परे छवि नान्तस्य पदस्य रुः स्यात् न तु प्रशान् शब्दस्य इति। अप्रशान् न प्रशान् अप्रशान् तदपि विग्रहे वक्तव्यं, न प्रशान् अप्रशान् नै तत्पुरुषसमासः। अनुनासिकपक्षे अनुस्वारपक्षे च रूपाणि प्रदर्शनीयानि सन्ति। चक्रिन्त्रायस्व, चक्रिंस्त्रायस्व, चक्रिंस्त्रायस्व इति उदाहरणं। चक्रिन्त्रायस्व, चक्रिन्त्रायस्व इति स्थिते अत्र नश्चव्यप्रशान्। अम्परे छवि तुरु आ मिलित्वा त्रा इति जातं, तुरु। अत्र अम् अस्ति, अम् अस्ति रेफः, तस्मात् पूर्वं छव् अस्ति तकारः, छौ छ ठ थ चट त तकारः। अतः अम्परे छव् अस्ति, अत्र नान्तं पदमस्ति चक्रिन् इति, नान्तस्य पदस्य। हे चक्रिन्, विष्णुः उच्यते चक्रिन्, चक्रि इत्यनेन नान्तं पदमस्ति, अतः तत्र नान्तस्य पदस्य रु भवति। अनुबन्धलोपे चक्रिर् त्रायस्व। अत्रानुनासिकः पूर्वस्यत्वा, अत्र रूप्रकरणे नश्चव्यप्रशान् इति सूत्रमस्ति। यथा पूर्वं पुमः खयं परे समस्सुटि इत्यादीनि सूत्राणि तत्प्रकरणे आसन्, तद्वत् नश्चव्यप्रशान् इति सूत्रमपि रूप्रकरणे अस्ति। अतः रूप्रकरणे अस्ति चेत् अत्रानुनासिकः पूर्वस्यत्वा इति सूत्रेण रेफात् पूर्वम् अनुनासिकः भवति। विकल्पेन अनुनासिकः न भवति चेत् अनुस्वारः भवति। इदानीं चक्रिर् इति पदम्, अतः खरवसानयोर्विसर्जनीयः इति उभयत्रापि विसर्गे चक्रिः त्रायस्व, चक्रिः त्रायस्व इति जातम्। इदानीं विसर्जनीयस्य सः इति एकं सूत्रमस्ति। श्वः एतत् सूत्रं पठामः। विसर्जनीयस्य सः, खरिपरे विसर्जनीयस्य सः स्यात्। खर् अस्ति अत्र तकारः, खरिपरे विसर्जनीयस्य विसर्गस्य स इति आदेशः भवति। स आदेशः भवति चेत् चक्रेस्त्रायस्व, चक्रेस्त्रायस्व इति रूपं सिद्ध्यति। गृहकार्यं। समस्सुटि इति सूत्रस्य अर्थः कः? अत्रानुनासिका सूत्रं पूरयेत। तृतीयः प्रश्नः, अनुनासिका डैश् डैश् सूत्रं पूरयेत। खरि अवसाने च परे रेपस्य पदान्तरेपस्य विसर्गविधायकं सूत्रं किम्? संस्कर्ता संस्कर्ता इति द्वयोः रूपयोः सिद्धिः कार्या। पुंस्कोकिलः इति रूपस्य सिद्धिः कार्या। नश्चव्यप्रशान् इति सूत्रं यथा ग्रन्थं व्याख्यातु। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।